శ్రీ విష్ణు రూపాయ నమ శివాయ అందరికీ నమస్కారం అరుణగిరి స్పిరిచువల్ లైఫ్కి స్వాగతం మీరు మొదటిసారిగా మా ఛానల్ చూస్తున్నట్లయితే ఇలాంటి మరెన్నో మంచి మంచి వీడియోస్ కోసం తప్పకుండా సబ్స్క్రైబ్ చేసి ఈ ఛానల్ని ముందుకు తీసుకెళ్తారని ప్రార్థిస్తున్నాము महालक्ष्मीर्महाकाली महाकन्यासरस्वती भोगवैभवसन्तात्रि भक्तानुग्रहकारिणी जय चाविजय चैव जयन्ती अपराजिता कुब्जिका कालिकशस्त्री का वीणापुस्तकधारिणी पिप्पल च विशालाक्षि रक्षोऽग्निवृष्टिकारिणी दुष्टविद्राविनीदेवी सर्वोपद्रवनासिनी अर्धनारीश्वरी देवी भार्गवी पूजाक्षी ओद्य सर्वोपनिषदास्थितां एतकी मल्लिकशोका वाराही धरणी ध्रुवा नारसिंही महोग्रास्या भक्तनामार्तिनासिनी कैवल्या पदवी पुण्या कैवल्या ज्ञानलक्षिताम् भ्रमसम्पत्तिरूपा च भ्रमसम्पत्तिकारिणी सर्वमङ्गलसम्पन्ना साक्षात् मङ्गलदेवता देही हृद्दीपिका दीप्तिजीष्मपापप्रणासिनीं वीरद्राजन्तु भयाग्नी च विषरोगादिभञ्जनी सदसन्तसदसिद्धा रुषश्चित्रनिवारिणीं मङ्गलं मङ्गलं त्वं देवदानं च देवताम् स्वमुतमोतमाणं च श्रियपरमामृतं धनधान्याभिवृद्धिश्च सार्वभौमसुगोश्रया आन्दोलिकादिसौभाग्यं मत्तेपादिमहोदया पुत्रपौत्राभिवृद्धिश्च विद्यभोगबलादिकम् आयुरारोग्यसम्पत्ति अष्टैश्वर्यं त्वमेवाहि देवी देहि धनं देवी देहि यशोमयी कीर्तिं देहि सुखं देहि प्रसीता हरिवल्लभे